सर्वे वेदा यत्पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीम्योमित्येतत्। सर्वेभ्यः प्रणामाः। अहं मोनिका बोल्ला केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुरपरिसरस्य व्याकरणविद्याशाखायाः प्राध्यापिका अस्मि। सम्प्रति अहम् अस्माकं भारतीयज्ञानपरम्परायाम् आधुनिकभाषाविज्ञाने च भाषायाः उद्गमस्य सिद्धान्तः कः प्रतिपादितः, तयोः साम्यं वैषम्यं वा, तत्र कः सिद्धान्तः विज्ञानसम्मतः इति विषयं भवतां पुरस्तात् किञ्चित् प्रस्तौमि। आधुनिकभाषावैज्ञानिकैः भाषायाः उद्गमस्य 9 सिद्धान्ताः प्रतिपादिताः। ये MA संस्कृतकक्षायां भाषाविज्ञानस्य पाठ्यक्रमे पाठ्यन्ते ते सन्ति। प्रथमः दैवी उत्पत्ति सिद्धान्तः, डिवैन ओरिजिन, अर्थात प्रथमं देवानाम् उत्पत्तिः ततः देवेभ्यः भाषायाः उत्पत्तिः इति। अयं सिद्धान्तः तर्कसङ्गतो नास्ति, यतोहि दैवी उत्पत्तिः स्यात् तर्हि समस्तस्य जगतः एका एव भाषा स्यात् इति मत्वा अग्रे अन्यान् सिद्धान्तानाः। द्वितीयः संकेतसिद्धान्तः, सिम्बॉलिक थ्योरी। तृतीयः धातुसिद्धान्तः, रूट थ्योरी। चतुर्थः अनुकरणसिद्धान्तः, बौबौ थ्योरी। पञ्चमः आवेशसिद्धान्तः, कुहुकू थ्योरी। षष्ठः श्रमध्वनिसिद्धान्तः, यो हे हो थ्योरी। सप्तमः इङ्गितसिद्धान्तः, जस्ट्रल थ्योरी। अष्टमः सम्पर्कसिद्धान्तः, कॉन्टेक्ट थ्योरी। नवमः समन्वितसिद्धान्तः। अत्र पूर्वसिद्धान्तापेक्षया परसिद्धान्तः तर्कसङ्गतः इत्यनुमीय आधुनिकभाषाविचारकैः सर्वान् पूर्वोक्तान् सिद्धान्तान् सम्मेल्य एकः समन्वितसिद्धान्तः प्रतिपादितः। एतस्मिन् सिद्धान्ते प्रतिपादितं यत् प्राग्मनुष्योत्पत्तिः ततः मनुष्येभ्यः भाषायाः उत्पत्तिर्भवति इति। प्राग्मनुष्यः सङ्केतैः व्यवहारं करोति स्म। यदा सः सङ्केतव्यवहारे काठिन्यमनुभवति तदा पदार्थानां तत्तध्वनिम् अनुसृत्य पदार्थानां नामकरणम् अकरोत्। यथा काव् काव् इति ध्वनिना काकः, कू कू इति ध्वनिना कोकिलः। जलपानसमये निःसृतेन पा पा इति ध्वनिना पा धातुः इत्यादयः। ततः स स्वभावावेशान् क्रोधादीन् प्रकटयितुं स्वसमूहे व्यवहारार्थं क्रमशः भाषायाः विकासम् अकरोत्। तदेवं लिङ्ग्विस्टिक्स् विद्वांसः प्राक् मनुष्योत्पत्तिः ततः भाषोत्पत्तिः इति वदन्ति। सम्प्रति भारतीयज्ञानपरम्परायां वेदेषु, उपनिषत्सु, पुराणादिषु, व्याकरणे च भाषायाः उद्गमसिद्धान्तः कः प्रतिपादितः इति चेत् तत्र वाक्यपदीयस्य मङ्गलश्लोकं सुप्रसिद्धं वर्तते। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः इति। अत्रोच्यते वस्तुतः शब्दः ब्रह्मैव, ब्रह्मणः पृथं नास्ति। तेनैव शब्दब्रह्मणः समस्तस्य जगतः प्रक्रिया अर्थभावेन विवर्तते। अर्थात् शब्देनैव समस्तस्य जगतः स्थावरपदार्थानां, जङ्गमादीनां, देवानां, मनुष्यादीनां, प्राणिनां चोत्पत्तिः इत्याशयः। तदेवोच्यते ऋग्वेदे वागेव विश्वा भुवनानि जज्ञे वाचैः सर्वममृतं मर्त्यं च इति। तैत्तरीयब्राह्मणे च स भूरिति व्याहरत् स भूमिमसृजत। ननु तत् शब्दब्रह्म कीदृशं वर्तते, किं तस्य स्वरूपं, येन वयं शब्दब्रह्म जानीम इति चेत् तत्र प्रथमम् एतत् ज्ञेयम्। शब्दब्रह्मैव प्रकृतिः इत्युच्यते।
प्रणवप्रकृतिरूपत्वात् सा सीता प्रकृतिरुच्यते इत्युक्तं सीतोपनिषदि। तस्य प्रणवरूपस्य प्रकृतेः मुख्यतः द्वौ अंशौ भवतः, प्रकाशांशः विमर्शांशश्च। प्रकाशे विमर्शेणैव गतिर्भवति, एतद् ध्येयम्। अन्यथा प्रकाशः स्वयं गतिरहित एव। अत्र सैन्स् एकपात् स्थूलं वर्तते। विज्ञाने प्रतिपादितं यत् लाइट इज ए फॉर्म ऑफ एनर्जी, परम् इतोपि सूक्ष्मतां यामश्चेत् प्रकाशविमर्शयोः पार्थक्यं ज्ञायते। तत्र प्रकाशांशेन पदार्थसृष्टिः, विमर्शांशेन च व्यक्तशब्दसृष्टिर्भवति। ते द्वे अपि सृष्टि स्थूल सूक्ष्म सूक्ष्मतर सूक्ष्मतमभेदात् चतुर्विधे। तत्र अस्माकं स्थूलश्रोत्रेण स्थूलशब्दस्यैव ज्ञानं भवति, नान्येषाम्। नन्वेवं तस्य शब्दतत्त्वस्य स्वरूपं स्थूलरूपे अस्माभिः कथं ज्ञेयम् इति चेत् आह तपस्वी भर्तृहरिः सत्या विशुद्धिस्तत्रोक्ता विद्यैवैकपदागमा युक्ता प्रणवरूपेण सर्वबाधाविरोधिनी इति। तच्छब्दतत्त्वं सर्वैः ज्ञानिभिः व्यक्तरूपेण प्रणवः इत्युच्यते। स प्रणवः एकपदागमः ओम् इत्यर्थः। तदुक्तं माण्डूक्योपनिषदि। ओमित्येकाक्षरमिदं सर्वं। ध्यानबिन्दूपनिषदि च ओङ्कारप्रभवं सर्वं त्रैलोक्यं सचराचरम् इति। ननु तस्माच्छब्दब्रह्मणः सृष्टिप्रक्रिया कथं निष्पद्यते इति चेत् प्रश्ने गोपालोत्तरतापिन्युपनिषदि इत्थं प्रतिपादितं वर्तते। पूर्वमेकमेवाद्वितीयं ब्रह्मासीत्, तस्मादव्यक्तमेकाक्षरम्, तस्मादक्षरान् महतोऽहङ्कारः, तस्मादहङ्कारात् पञ्चतन्मात्राणि, तेभ्यो भूतानि, तैरावृतमक्षरम् इति। एतदेव अव्यक्तमेकाक्षरं सांख्यैः प्रकृतिरित्युच्यते। यथा तं प्रकृतिर्महान् महतोऽहङ्कारः अहङ्कारात् पञ्चतन्मात्राणि इत्यादिना। तस्मादेव अव्यक्तात् शब्दतत्त्वात् व्यक्तस्वरूपस्य अकारस्य उत्पत्तिर्भवति। ततः अन्ये वर्णाः उत्पद्यन्ते। उक्तं च तैत्तरीयारण्यके अकारो वै सर्वा वाक् सैषा स्पर्शोष्मभिव्यज्यमाना बह्वी नानारूपा च भवति इति। तथैव अन्यस्य जगतः उत्पत्तौ अव्यक्तोपनिषद्युक्तम् अथ प्रजापतिर्लोकान् सिसृक्षमाणस्तस्य विद्यया यानि त्रिंशदक्षराणि तेभ्यस्त्रिलोकान् इति। तद्वदेव शब्द इति चेन्नातः प्रभवात् श्रुतिस्मृतिभ्यामित्युक्तम् इति ब्रह्मसूत्रस्य भाष्येऽपि एतन्निपुणतरम् उपादितम्। तत्रोक्तम् एवं वर्तते। प्रथमं विमर्शशक्तेर्हकार उत्पन्नस्, ततः प्रकाशात् व्योम, ततो विमर्शात् ककारस्, ततः प्रकाशात् वायुः, ततो विमर्शाद् रेफः, ततः प्रकाशात् अग्निः, ततो विमर्शात् सकारः, ततः प्रकाशात् जलम्, ततो विमर्शाल्लकारः, ततः प्रकाशात् पृथिवी इति। इतोऽधिकं प्रणवस्य इतरे कति विभागाः, तत्र केनांशेन कस्योत्पत्तिः, देवतानां कथमुत्पत्तिः, संख्यायाः उत्पत्तिः कथम् इत्यादि ज्ञानाय सविस्तरम् उपनिषत्सु द्रष्टव्यम्। विषयेऽस्मिन् महन्तः वैयाकरणाः रामयत्नशुक्लवर्याः स्वीये शोधप्रबन्धे आहुः द्वयोरनयोः शब्दार्थयोः व्यक्तावस्थयोर्विचारे कृते प्रथमतः शब्दः ततो अर्थः इति व्यवहारक्रमो वक्तुं शक्यते इत्युक्तं तैः। जैमिनिनापि जैमिनिसूत्रे औत्पत्तिकश्च शब्दस्यार्थेन सम्बन्धः इत्युक्तम्। तदेवं शब्दः नित्यः, तत एव जगदुत्पत्तिः।
न तु मनुष्येभ्यः शब्दोत्पत्तिर्भवति इति दिङ्मात्रं निरूप्य अस्य सिद्धान्तस्य वैज्ञानिकतां सम्प्रति विचारयामः। ननु लोके लोहादीनाम् आकृतीनाम् आघातेन ध्वनिः श्रूयते, परं ध्वनेस्तु आकृतयः न दृश्यन्ते इति चेत् इदमत्र बोध्यम्। वस्तुतः ध्वनिना अर्थात् शब्देनैव आकृतिर्निर्मीयते। आकृतौ च ध्वनेः कारणभूतत्वात् ध्वनिः तस्मिन् विद्यमानास्ति व्यज्यते इति बोध्यम्। एतदेव विज्ञानेनापि टोनोस्कोप इति यन्त्रं निर्माय प्रमाणीकृतं वर्तते। तत्र टोनोस्कोप किमिति चेत् द्रष्टुं शक्यते। A tonoscope is a device that visually represents sound vibrations. A tonoscope can produce a visual representation of an audible sounds. इति एतेन यन्त्रेण कस्मात् ध्वनेः कस्य आकृतेः निर्माणं भवति इति ज्ञातुं शक्यते। अत एव मन्त्रेषु शक्तिरिति वृद्धैरुच्यते स्म, सम्प्रत्यपि उच्यते एव। इत्येवं प्रस्तूय विस्तरात् विरिरन्सामहे। नास्ति नादात् परो मन्त्रो न देवः स्वात्मनः परः, नानुसन्देहे परा पूजा, न हि तृप्तेः परं सुखम्। धन्यवादाः, प्रणामाः।